संचार पद्धति एकादशी अग्रतस्ते गमिष्यामि मृद्गन्ती कुशकंटकान् इति सीतापि यद्वृत्तिमियेष प्रणमामिताम् अग्रतस्ते गमिष्यामि मृद्गन्ती कुशकंटकान् इति सीतापि यद्वृत्तिमियेष प्रणमामिताम् शरदशतमं दपादुके स्याम् समयाहूत पितामहस्तुतानि मणिमण्डपिकासुरङ्गभर्तुः त्वदधीनानि गतागतानि पश्यन् त्वदधीनपरिक्रमो मुकुन्दः तदधीनस्तव पादुके विहारः इतरेतरपारतन्त्र्यमित्थम् युवयोसिद्धमनन्यतन्त्रभूम्नोः रजसा तमसा च दुष्टसत्त्वे गहने चेतसि ममके मुकुन्दः उचितं मृगया विहारमिच्छन् भवती मातृतपादुके पदाभ्याम् क्षमया जगतामपि त्रयाणाम् अवने देवि पदावनि त्वयैव अभिगम्यतमोऽपि संश्रितानाम् अभिगन्ता भवति स्वयं मुकुन्दः शिरसा भवतीं दधाति कश्चित् विधृतः कोऽपि पदस्पृशा भवत्या उभयोर्मधुवैरिपादरक्षे त्वदधीनां गतिमामनन्ति सन्तः स्पृशतः शिरसा पदेन च त्वां गतिमुद्दिश्य मुकुन्द पादुके द्वौ अवरोहति पश्चिमः पदात् स्वात् अधिरोहत्य नघस्तदेव पूर्वः समयेष्वपदिश्य जैत्रयात्रां विविधान्तः पुरवागुराव्यतीतः नियतं मणिपादुके भवत्या रमते वर्त्मनि रङ्गसार्वभौमः निज संहरण प्रसक्तलास्यं चरति त्वामधिरुह्य रङ्गनाथः पदरक्षिणि पावन त्वमास्ताम् रसिकास्वादमतः परं न विद्मः पदयोरनयोः परस्य पुंसः तदनुग्राह्य विहारपद्धतेर्वा शिरसो मणिपादुके श्रुतीनां मनसो वा मम भूषणं त्वमेका कृपया मधुवैरिपादरक्षे कठिने चेतसि मामके विहर्तुं मकुटेषु दिवौकसां विधत्ते भवती रत्नविसंस्थूलेषु योग्यान् चरणद्वयमर्भकस्य शौरेः शरदं भोरुहचातुरीधुरीणं शकटासुरताडनेऽपि गुप्तं तव शक्त्या किल पादुके तदासीत् उत्तस्तुषोरङ्गशयस्य शेषात् आस्थानसिंहासनमारुक्षोः मध्ये निशान्तं मणिपादुके त्वां लीलापदन्याससखीं प्रपद्ये प्राप्ताधिकाराः पतयः प्रजानाम् उत्तंसितामुत्तमपादुके त्वाम् रङ्गेषितु स्वैरविहारकाले संयोजयन्त्यघ्रिसरोजयुग्मे त्वयानुबद्धां मणिपादरक्षे लीलागतिं रङ्गशयस्य पुंसः निशामयन्तो न पुनर्भजन्ते संसारकान्तारगतागतानि व्यूहानुपूर्वी रुचिरान् विहारान् पदक्रमेण प्रतिपद्यमाना बिभर्षि नित्यं मणिपादुके त्वं मुरद्विषो मूर्तिरिव त्रिलोकीं पदेषु मन्देषु महत्स्वपि त्वं निरन्ध्रसंश्लेषवती मुरारेः प्रत्यायनार्थं किल पादुकेन स्वाभाविकं दर्शयसि प्रभावम् कृपाविशेषात् क्षमया समेतां प्रवर्तमानां जगतो विभूत्यै अवैमि नित्यं मणिपादुके त्वाम् आकस्मिकीं रङ्गपतेः प्रसक्तिम् उपागतानामुपतापशान्त्यै
सुखावगाहां गतिमुद्वहन्तीं पश्यामि शौरे पदवाहिनीं त्वां निम्नेषु तुङ्गेषु च निर्विशेषां सह प्रयाता सततं प्रयाणे प्राप्तासने संश्रितपादपीठा अलङ्घनीया सहजेन भूम्ना छायैव शौरेर्मणिपादुके त्वं पदस्पृशा रङ्गपतिर्भवत्या विचक्रमे विश्वमिदं क्षणेन तदस्य मन्ये मणिपादरक्षे त्वयैव विख्यातमुरुक्रमत्वम् सञ्चारयन्ती पदमन्वतिष्ठः सहायकृत्यं मणिपादरक्षे मातस्त्वमेकामनुवंशगोप्तुः गोपायतो गौतमधर्मदारान् त्वत्तस्त्रिविष्टपचरान् सपत्नयिष्यम् आरुह्यतार्क्ष्यमवरुह्य च तत्क्षणेन शुद्धान्तभूमिषु पुनर्मणिपादरक्षे विश्राम्यति त्वयि विहारवशेन शौरिः विक्रम्य भूमिमखिलां बलिना प्रदिष्टां देवे पदावनि दिवं परिमातुकामे आसीदतो दिनकरस्य करोपतापात् संरक्षितुं पदसरोजमुपरीयभूस्त्वं त्वत्सङ्गमान्ननुसकृद्विधि संप्रयुक्ता शुद्धिं परामधिजगाम शिवत्वहेतुं रङ्गाधिराजपदरक्षिणि कीदृशी सा गङ्गा बभूव भवदीयगतागतेन वृद्धिं गवां जनयितुं भजता विहारान् कृष्णेन रङ्गरसिकेन कृताश्रयायाः सञ्चारतस्तव तदा मणिपादरक्षे वृन्दावनं सपदि नन्दनतुल्यमासीत् मातस्त्रयीमयतया चरणप्रमाणे द्वे विक्रमेषु विविधेषु सहायभूते नाथस्य साधुपरिरक्षणकर्मणि त्वम् दुष्कृद्विनाशनदशासु विहङ्गराजः पादावनि क्वचन विक्रमणे भुजानां पञ्चायुधीकररुहैर्भजते विकल्पम् नित्यं त्वमेव नियता पदयोर्मुरारेः तेनासि नूनमविकल्पसमाधियोग्या अक्षेत्रविद्भिरधिगन्तुमशक्यवृत्तिः मातस्त्वया निरवधिर्निधिरप्रमेयः रथ्यान्तरेषु चरणावनिरङ्गसङ्गी वात्सल्यनिघ्नमनसा जनसात्कृतोऽसौ सम्पद्यते समुचितं क्रममाश्रयन्त्या सद्वत्मना भगवतोऽपि गतिर्भवत्या इष्टे पदावनि पुनः कैवेतरेषाम् व्यावर्तनस्य विषमादपथप्रचारात् रङ्गेश्वरेण सकलस्य विशेषभाजो लिलोचितेषु तव रत्नशिलातलेषु मध्ये स्थितानि कतिचिन्मणिपादरक्षे सभ्यान् विशेषमनुयोक्तुमिति प्रतीमः नित्यं पदावनि निवेश्य पदं भवत्यां निष्पन्दकल्पपरिमेयपरिच्छदानि शृङ्गारशीतलतराणि भवन्ति काले रङ्गेश्वरस्य ललितानि गतागतानि भोगार्चनानि कृतिभिः परिकल्पितानि प्रीत्यैव रङ्गनृपतिः प्रतिपद्यमानः पश्यत्सु नित्यमितरेषु परिच्छदेषु प्रत्यायनं भजति काञ्चन पादुके त्वाम् अन्तस्तृतीयनयनैः स्वयमुत्तमाङ्गैः आविर्भविष्यदतिरिक्तमुखाम्बुजैर्वा न्यस्यन्ति रङ्गरसिकस्य विहारकाले वारक्रमेण कृतिनो मणिपादुके त्वाम् रङ्गेश्वरे समधिरूढविहङ्गराजे मातङ्गराज विधृतां मणिपादुके त्वाम् अन्वासते विधृतचारुसितातपत्राः स्वर्गौकसः सुभगचामरलोलहस्ताः
विष्णोः पदं गतिवशाद् अपरित्यजन्तीं लोकेषु सत्यविषमेषु समप्रचाराम् अन्वेतुमर्हति धृतामखिलैः सुरेन्द्रैः गङ्गाकसं नु गरुडध्वजपादुके त्वाम् भिक्षामपेक्ष्य तनुजेन्द्रगृहं प्रयातुः गुप्त्यै गवां विहरतो वहतश्च दूत्यम् तत्तादृशानि चरणावनिरङ्गभर्तुः त्वत्सङ्गमेन सुभगानि विचेष्टितानि निर्व्यज्यमाननवताललयप्रथिम्ना निर्यन्त्रणेन निजसञ्चरणक्रमेण मृद्गासिरङ्गनृपतेर्मणिपादुके त्वम् दुःखात्मकान् प्रणमतां दुरितप्ररोहान् नित्यं य एव जगतो मणिपादरक्षे सत्तास्थितिप्रयतनेषु परं निदानम् सोऽपि स्वतन्त्रचरितः त्वदधीनवृत्तिः का वा कथा तदितरेषु मितं पचेषु निर्विष्टनागशयनेन परेण पुंसा न्यस्ते पदे त्वयि पदावनिलोकहेतोः स्वर्गौकसां त्वदनुधावन तत्पराणां सद्यः पदानि विपदामुपदं भवन्ति शरदुपगमकाले सत्यजन्योगनिद्रां शरणमुपगतानां त्राणहेतोः प्रयास्यम् जलति दुहितुरङ्कान् मन्दमादाय देवी त्वयि खलु निदधाति स्वं पदं रङ्गनाथः स्पृशसि पदसरोजं पादुके निर्विघातम् प्रविशसि च समस्तां देवि शुद्धान्तकक्ष्याम् अपरमपि मुरारेः पूर्वमाभीरकन्यासु अभिसरणविधीनामग्रिमा साक्षिणी त्वम् प्रतिभवनमनन्ये पादुके त्वत्प्रभावात् विविधवपुषि देवे विभ्रमद्यूतकाले अभिलषितसपत्नी गेहयात्रा विघातम् ग्लहयति रहसि त्वां षोडशस्त्रीसहस्रम् तटभुवि यमुनायाश्चन्नवृत्तौ मुकुन्दे मुहुरधिगमहेतोर्मुह्यतां यौवतानाम् शमयितुमलमासीत् शङ्खचक्रादिचिह्ना प्रतिपदविचिकित्सां पादुके पद्धतिस्ते अधिगतबहुशाखान् मञ्जुवाचशुकादीन् सरसिजनिलयाया प्रीतये सङ्ग्रहीतुम् प्रकटितगुणजालं पादुके रङ्गबन्धो उपनिषदटवीषु क्रीडितं त्वत्सनाथम् मुनिपरिषदि गीतं गौतमी रक्षणं ते मुहुरनुकलयन्तो मञ्जुवाचशकुन्ताः उषसि निजकुलायादुत्थिता दण्डकेषु स्वयमपि पदरक्षे स्वैरमां रेडयन्ती यमनियमविशुद्धैर्येन पश्यन्ति चित्तैः श्रुतिषु चुलुकमात्रं दृश्यते यस्य भूमा सुलभनिखिल भावं मांसदृष्टेर्जनस्य स्वयमुपहरसि त्वं पादुके तं पुमांसम् निजमिव निरपायं त्वामनादृत्य मोहात् अहमिव मम दोषं भावयन् क्षुद्रमर्थम् मयि सति करुणाया पूर्णपात्रे त्वया किं परमुपगमनीयः पादुके रङ्गनाथः कमपि कनकसिन्धोः सैकते सञ्चरन्तं कलशजलधि कन्यामेदिनी दत्तहस्तम् अनिशमनुभवेयं पादुके त्वय्यधीनं सुचरितपरिपाकं सूरिभिः सेवनीयम् परिसरमुपयाता पादुके पश्यमातः कर्णविलयखेदात् कान्तिशीके विवेके पुरुषमुपनयन्ती पुण्डरीकाक्षमग्रे पुनरुदरनिवासक्लेशविच्छेदनं नः सा मे भूयात् सपदि भवती पादुके तापशान्त्यै यामारूढो दिवमिव शुभैः सेव्यमानो मरुद्भिः सौदामन्या सह कमलया सह्यजावृद्धिहेतुः
काले काले सरति करुणावर्षितः कृष्णमेघः सत्याल्लोकात् सकलमहितात् स्थानतो वारगूणाम् शङ्के मातः समधिकगुणं सैकतं सह्यजायाः पूर्वं पूर्वं चिरपरिचितं पादुकेः यत्यजन्त्या नितो नाथस्तदिदमितरन्नीयते न त्वयासौ अग्रे देवि त्वयि सुमनसामग्रिमैरन्तरङ्गैः विन्यस्तायां विनयगरिमावर्जितादुत्तमाङ्गात् दत्ते पादं दरमुकुलितं त्वत्प्रभावातिशङ्की देवश्रीमान् दडुजमथनो जैत्रयात्रास्मनन्यः पौरोदन्तान् परिकलयितुं पादुके सञ्चरिष्णोः व्यक्ताः व्यक्ता वशिकविशिकावर्तिनीरङ्गभर्तुः वेलातीतश्रुतिपरिमलैर्व्यक्तिमभ्येति काल्ये विन्यासैस्ते विबुधपरिशं मौलिविन्यासदृश्यैः आसंस्काराद्विजपरिषदा नित्यमभ्यस्यमाना श्रेयो हेतुशिरसि जगतः स्थायिनी स्वेन भूम्ना रङ्गाधिशे स्वयमुदयिनी क्षेप्तुमन्धं तमिस्रम् गायत्रीवत्रिचतुरपदा गण्यसे पादुके त्वम् भवतीं परस्य पुरुषस्य रङ्गिणो महिमानमेव मणिपादुमन्महे कथमन्यथा स्वमहिमप्रतिष्ठितः प्रतिष्ठसे त्वयि पदात्पदं प्रभुः तिथिरष्टमी यदवतारवैभवात् प्रथमातिथिस्त्रिजगतामजायत मणिपादुके तमुपनीय वीथिकासु अतिथीकरोषि तदनन्यचक्षुषाम् अपारप्रख्यातेरशरणशरण्यत्वयशसा ननु त्वं रङ्गेन्दोश्चरणकमलस्यापि शरणम् यया लभ्यः पङ्गुप्रभृतिभिरसौ रङ्गनगर प्रतोलीपर्यन्ते निधिरणगवाचां निरवधिः तत्तद्वासगृहाङ्गणप्रणयिनः श्रीरङ्गशृङ्गारिणो वाल्लभ्यादविभक्तमन्थरगतिस्त्वं मे गतिः पादुके लीलापङ्कजहल्लकोत्पलगलन्माद्वीकसेकोत्थिता यत्रामोदविकल्पना विवृणुते शुद्धान्तवारक्रमम् सम्भवतु पादरक्षे सत्यसुपर्णादिरौपबाह्यगणः यात्रा सुरङ्गभर्तुः प्रथमपरिस्पन्दकारणं भवति सम्भवतु पादरक्षे सत्यसुपर्णादिरौपबाह्यगणः यात्रा सुरङ्गभर्तुः प्रथमपरिस्पन्दकारणं भवति इति सञ्चारपद्धतिः समाप्ता।